श्री शिवाष्टोत्तर शतनाम स्तोत्रम् विनियोगः। अस्य श्री शिवाष्टोत्तर शतदिव्यनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमाशक्तिः श्री शाम्ब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नाम् अष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दे नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दे नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी
रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दे नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः श्रीविष्णुरुवाच
ॐ शिवो महेश्वरः शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दे नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधे भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दे नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधे भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा
सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दे नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दे नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः
गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भो पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भो पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः
वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रये मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः